स्थितस्य कमलोल्भवस्तवहिनाभिपङ्के रुगे कुतस्विदिदमम्बुधा उदितमित्यनालोकयन् तदीक्षणकुतूहलाल् प्रतिदिशं विवृत्ताननश्चतुर्वदनतामगाल् विकसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत्केवलं विलोक्य तदुपाश्रयं तव तनुं तु नालोकयन् क एष कमलोदरे महति निःसहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगाल् अमुष्य हि सरोरुह किमपि कारणं सम्भवेदिति स्म कृतनिश्चयस्स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीस्तदीयमतिमोहनं न तु कळेबरं दृष्टवान् ततः सकलनालिकाविवरमार्गगोमार्गयन् प्रयस्य शतवल्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवल्सरैर्दृढसमाधिबन्धोल्लसत्प्रबोधविशदीकृतः स खलु पत्मिनी सम्भवः अदृष्टचरमद्भुतं तव हि रूपम् अन्तर्दृशाव्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसल्कटकहारकेयूरयुं मणिस्फुरितमेखलं सुपरिवीतपीताम्बरम् कलायकुसुमप्रभं गळतलोल्लसत्कौस्तुभम् वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवन निर्मितौ कर्मठाम् इति द्रुहिणवर्णितस्वगुणबंहिमा पाहि माम् लभस्वभुवनत्रैरचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिरत्युत्कडेत्युदीर्य गिरमादधा मुदितचेतसंवेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरानवाप्य च तपोबलं मतिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्गजं वायुना भवद्बलविजृम्भितः पवनपाथसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव स प्रकल्प्य भुवनत्रयीं प्रववृते प्रजा निर्मितौ तथाविध कृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः।